अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणिकृतविदुः वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीम् अस्माकम् अनुमितेः स्वरूपं किञ्चित् विचारणीयम्। अनुमितिः, अनुमा, अनुमानम्। अनु इति पदस्य अर्थः पश्चात् इति, अनुसृत्य जायमानं, पश्चात् जायमानम् अनुसृत्य। मा अथवा मितिः शब्दद्वयमपि ज्ञानार्थकमेव। अनुमा इत्युक्तेपि पश्चात् जायमानं ज्ञानमेव अनुमितिः। मितिशब्देन अपि तदेव उच्यते। अत एव अनुमा अनुमितिः द्वयमपि समानार्थकाः शब्दाः। कस्य पश्चात् जायमानं ज्ञानम् इति भवति खलु, तदा उच्यते अनुमितेः। यदि अनुमितिः कार्यं भवति चेत् अनुमितेः कारणं प्रत्यक्षमेव भवति। प्रत्यक्षं विना अनुमितिः न जायते। यदि पश्यामः, उदाहरणार्थम् अस्माकं बहुवारं दृष्टं, यत्र कुत्रापि धूमः वर्तते चेत् महानसादिषु दृष्टमेव, यत्र कुत्रापि धूमः वर्तते तत्र वह्निः वर्तते इति अस्माकं व्याप्तिज्ञानं तु अस्माकं बुद्धौ वर्तते एव, ज्ञाने वर्तते एव। यदा वयं पर्वतसमीपे गच्छामः, तत्र अविच्छिन्नमूलां धूमरेखां पश्यामः। तत्र धूमं प्रथमं प्रत्यक्षं भवति अस्माकं पर्वते, इन्द्रियेण प्रत्यक्षमेव भवति। तत् प्रत्यक्षज्ञानानन्तरम् एव अस्माभिः अनुमीयते अत्र धूमः अस्ति चेत् वह्निः अपि अवश्यं भवति इति। तदेव अनुमीयते, वह्निः अनुमीयते किन्तु धूमः प्रत्यक्षः। अतः वह्नि अनुमानार्थं धूमः, वह्नेः अनुमितिः यदि तत्र अस्माकं भवति चेत् अस्माकं तत्र प्रत्यक्षस्यापि, तत्र धूमस्यापि प्रत्यक्षं भवेत्। तदेव कारणं भवति। तदेव उपजीव्यत्वम् इति उच्यते। कारणत्वं नाम उपजीव्यत्वं। प्रत्यक्षं तत्र कारणत्वरूपेण वर्तते, उपजीवकत्वं कार्यत्वरूपेण वर्तते इति। अत एव प्रसङ्गवशात् अस्माभिः पठितमेव खलु सर्वत्र। प्रसङ्गवशात् यदि कार्यनिरूपणे कारणस्य अवसरः आसीत् इति कारणम् उक्तं, तदा तत्र अन्यथा सिद्धिः आवश्यकमिति तदपि उक्तं। प्रसङ्गवशात् इति अस्माभिः दृष्टमेव अस्ति पुस्तकेषु। प्रसङ्गवशम् अत्र प्रत्यक्षार्थं किमर्थम् अनुमानखण्डः एव स्वीक्रियते इति चेत् उपजीव्य उपजीवकभावः एव, कारणकार्यभावः एव। तत्र सप्रसंग उपोद्घातः हेतुतावसरस्तथा निर्वाहकैक्य कार्यैक्य षोडशसंग। कार्यैक्ये इति द्विवचने उक्तं, षोडशसंगतिरुच्यते। संगतिः षड्विधः इति उच्यते। प्रसङ्गः यदा भवति तदेव हेतुत्वम् अपि भवति। अत्र हेतुपदेन कारणता कार्यता द्वयमपि स्वीकरिष्यते। तदेव कारणतारूपेण प्रत्यक्षः यदि भवति चेत् तत्र कार्यरूपेण अनुमितिः जायते। अत एव तत्र अनुमानखण्डः प्रत्यक्षखण्डानन्तरं निरूपणं क्रियते इति उच्यते। अतः अनुमानखण्डः व्यापारस्तु परामर्शः कारणं व्याप्तिधीर्भवेत् इति कारिके। परामर्शः व्यापारः, व्याप्तिधीः इत्युक्ते व्याप्तिज्ञानं, व्याप्तिबुद्धिः, व्याप्तिज्ञानं करणं भवेत् इति। अनुमायाम् इत्युक्ते, अनुमायाम् इत्युक्ते मा शब्दस्य मिति शब्दस्य चापि ज्ञानम् इत्येव अर्थम्। अनुसृत्य प्रत्यक्षम् अनुसृत्य ज्ञानं भवति तत् अनुमा, अनुमितिः इति वदामः। अनुमायाम् इत्युक्तौ अनुमितं। न्यायमानं लिङ्गं तु करणं नहि। न्यायमानं लिङ्गम् इत्युक्ते हेतुः, करणं नहि। यतः प्राचीनाः वदन्ति न्यायमानलिङ्गम् एव धूमः एव हेतुः एव, तत्र करणं पर्वतः वह्निमान् धूमः, धूमात् इत्यत्र। किन्तु ग्रन्थकारः वदति तत्तु करणं नहि, करणं न भवितुम् अर्हति। किमर्थम् इत्युक्ते अनागतादिलिङ्गेन। यतः तदा वदामः, यदा अनागतम् इत्युक्ते तत्र भविष्यत्काले इदानीं पर्यन्तं न आगतं, तेन अनागतशब्देन अतीतमपि स्वीकर्तुं शक्यते। भूतकाले यदा
अभूत् तदपि स्वीकर्तुं शक्यते। अनागतादिलिङ्गेन न स्यात् अनुमतिस्तदा। यदा करणम् इति लिङ्गमेव वदामः तदा वयं वदामः यदि इयं यज्ञशाला वह्निमती आसीत् अतीतधूमात् इति वदामः। तत्र यज्ञशाला वर्तते, वयं वदामः वह्निमती आसीत् अतीतधूमात्, तत्र कालवर्णः सर्वत्र वर्तते, अतः अतीतधूमात् इति वदामः। तत्र धूमः इदानीं वर्तते वा? वर्तमानकाले न वर्तते। हेतुः इदानीम् अस्ति वा? नास्ति। तदा तु तत्र अनुमतिः न जायते खलु। कथम् अनुमतिः जातम्? एवमेव इयं यज्ञशाला वह्निमती भविष्यति भावि धूमात् इति वदामः, भविष्यत्काले वदामः। अत्र धूमात् इति वर्तमानधूमः वर्तते वा? लिङ्गं वर्तते वा? न वर्तते खलु। तत्रापि अनुमतिः कथं भवेत्? किन्तु अनुमतिः भवति खलु। अतः वदति ज्ञायमानं लिङ्गं करणं नहि, लिङ्गज्ञानमेव करणम् इति वदति। अनागतादिलिङ्गेन न स्यात् अनुमतिस्तदा। तदा अनुमतिः कथं भवेत्? न भवति अनागतादिलिङ्गेन। तदा कारणं नास्ति चेत्, तदा कारणाभावे कारणमेव नास्ति, धूमः एव नास्ति चेत् तत्र कार्यः सम्भवति, अनुमतिः भवति इति चेत् व्यभिचारः भवेत् खलु। अतः लिङ्गज्ञानमेव अनुमतेः कारणम् इति वदति ग्रन्थकारः। अतः अनुमतिं यत्पादयति व्यापारस्तु इति। अनुमितौ व्याप्तिज्ञानं करणं परामर्शः व्यापारः। करणम् इत्युक्ते अस्माभिः पठितमेव, व्यापारजनकं सति यथा साधारणकारणं भवति तत् करणं भवति। परामर्शः व्यापारः, व्यापारः तज्जन्यत्वे सति तज्जन्यजनकत्वम् इति अस्माभिः पठितमेव आसीत्। तथा हि येन पुरुषेण महानसादौ धूमे वह्नेः व्याप्तिः गृहीता, पश्चात् स एव पुरुषः क्वचित् पर्वतादौ अविच्छिन्नमूलां धूमरेखां पश्यति, तदनन्तरं धूमः वह्निं व्याप्यः इत्येवं रूपं व्याप्तिस्मरणं तस्य भवति। पश्चाच्च वह्निं व्याप्य धूमवान् अयम् इति ज्ञानं स एव परामर्शः इत्युच्यते। व्याप्तिक्रमं तत्र अनुमतिक्रमम् अत्र ग्रन्थकारः वदति, अस्माभिः सर्वत्र दृष्टमेव। तदेव येन पुरुषेण, येन केनचिदपि पुरुषेण सर्वे, तत्र महानसादौ महानसं गतम् आसीत्, तत्र धूमं पश्यन् तत्र वह्निरपि दृष्टति, तदेव भूयो दर्शनेन पुनः पुनः तत्र महानसादौ यत्र धूमः पश्यति तत्र वह्निरपि अस्ति इति कारणात् वह्निधूमयोः मध्ये समानाधिकरण्यं गृहीतं भवति, नियतसाहचर्यं गृहीतं भवति, नियतसाहचर्यं गृहीतं भवति। अतः वह्निधूमयोर्मध्ये वह्नेः व्याप्तिः तत्र गृहीतं भवति, यत्र धूमः वर्तते तत्र वह्निरपि वर्तते इति। पश्चात् स एव पुरुषः क्वचित् पर्वतादौ, पर्वतसमीपं गच्छति, तत्र अविच्छिन्नमूलां तत्र विच्छिन्नं न स्यात्, मूलात् यः धूमः वर्तते, यतः अविच्छिन्नमूलमिति किमर्थं वदति? यदि वायुना आनीतं धूमः अन्यत् पर्वते गच्छति, तत् पर्वते अपि वह्निः अस्ति इति अनुमतिः जायते वा चेत् नास्ति, तत् उपरि धूमः वर्तते, अविच्छिन्नमूला न भवति खलु। अतः पर्वतादौ अविच्छिन्नमूलां यत्र वह्निः तत्रस्थ धूमः उपरि यदा गच्छति अविच्छिन्नमूलां, तत्र धूमरेखां पश्यति, तदनन्तरं धूमः वह्निं व्याप्यः इत्येवं रूपं व्याप्तिस्मरणं तस्य भवति। धूमः वह्निव्याप्यः, धूमः इत्युक्ते धूमेः वह्निर्व्याप्तिः गृहीते, यत्र यत्र धूमः तत्र वह्निः इति गृहीतं भवति। धूमः इत्युक्ते यत्र यत्र हेतुः तत्र साध्यम् इति गृहीतं भवति। अत्रापि यत्र हेतुः साध्यव्याप्यः, हेतुः धूमः खलु, साध्यं वह्निः, अतः धूमः वह्निव्याप्यः, हेतुः साध्यव्याप्यः इत्येवं रूपं व्याप्तिस्मरणं तस्य भवति। पश्चाच्च वह्निव्याप्य धूमवान् अयम् इति ज्ञानं, तदनन्तरं किं भवति? वह्निव्याप्य साध्यव्याप्य हेतुमान् अयम् इत्युक्ते तत् पक्षः, पर्वतः, साध्यव्याप्य हेतुमान् अयं पक्षः इति तदेव परामर्शः इत्युक्ते। तदनन्तरं पर्वतः वह्निमान् इति अनुमतिः जायते। एवं परामर्शानन्तरं पर्वतः इत्युक्ते पक्षः वह्निमान् साध्यवान्, पक्षः साध्यवान् इति अनुमतिरपि जायते। अत्र प्राचीनास्तु व्याप्यत्वेन न्यायमानं लिङ्गम् अनुमतिकारणम् इति वदन्ति, तद्दोषयति न्यायमानम् इति। प्राचीनाः किं वदन्ति? व्याप्यत्वेन नेतसाहचर्यम् इति यदपि वयं वदामः,
वह्निधूमयोर्मध्ये साहचर्यं वर्तते, किन्तु धूमे तु निहितसाहचर्यं वर्तते। यत्र वह्निः न भवति तत्र धूमः कदापि न भवति खलु, किन्तु वह्निः तावद्वा इत्युक्ते न। वह्निः यत्र धूमः अस्ति तत्रापि वर्तते, यत्र धूमः नास्ति। यदि उदाहरणार्थं वयं ग्यास् चूलिकायां स्वीकर्तुं शक्यते, इण्डक्शन् चूलिकां, गीज़र् या हीटर्, सर्वत्र वह्निः अस्ति किन्तु धूमः नास्ति खलु। अतः धूमभावस्थलेषु अपि वह्निः वर्तते, किन्तु धूमः नियतसाहचर्ये धूमे एव वर्तते। यत्र वह्निः भवति तत्र एव धूमः भवति, अन्यथा धूमः न भवति। न्यायमानं लिङ्गम् अनुमितिकरणम् इति प्राचीनाः वदन्ति। न्यायमानं लिङ्गम् इत्युक्ते हेतुः तद् धूमः इति वदामः। पर्वतः वह्निमान् धूमः इति वदामः, तत्र धूमः इति लिङ्गमेव। अनुमितिकरणम् इति वदन्ति, तद् दोषयति ग्रन्थकारः न्यायमानमिति। लिङ्गस्य अनुमिति अकरणत्वे युक्तिम् आह अनागतादि। किमर्थं लिङ्गस्य अनुमिति अकरणत्वम् उक्तं ग्रन्थकारेण, करणत्वं नास्ति इति किमर्थम् उक्तम् इत्युक्ते युक्तिम् आह अनागतादि। यदि अनुमितौ लिङ्गं करणं स्यात् तदा अनागतेन लिङ्गेन विनष्टेन च, अनागतेन इत्युक्ते भविष्यत्काले। इयं यज्ञशाला वह्निमती भविष्यति भाविधूमात् इति, तदेव विनष्टेन इत्युक्ते भूतकाले। इयं यज्ञशाला वह्निमती आसीत् अतीतधूमात् इति। तेन च अनुमितिः न स्यात्, यतः तत्र वर्तमानधूमः लिङ्गमेव नास्ति खलु। अतः कारणं नास्ति कार्यम् अभूत् इति व्यभिचारः भवेदिति खलु। अतः अनुमितिकरणस्य लिङ्गस्य तदानीम् अभावात् इति ग्रन्थकारः वदति। व्याप्यस्य पक्षवृत्तित्वधेः परामर्श उच्यते इति कारिका। व्याप्यस्य, व्याप्यः इत्युक्ते अत्र व्याप्तिविशिष्टस्य इति ग्रहणं नैयायिकानां। व्याप्तिविशिष्टस्य, व्याप्तिविशिष्टः कः? वह्निव्याप्यः खलु धूमः। व्याप्तिविशिष्टस्य पक्षेण सह, पक्षधर्मताज्ञानेन सह वैशिष्ट्य अवगाहि ज्ञानम् अनुमितो जनकम्। अनुमितो जनकं कारणं किं भवति? व्याप्तिविशिष्टस्य पक्षेण सह वैशिष्ट्य अवगाहि ज्ञानं। व्याप्तिविशिष्टः वह्निव्याप्य धूमः इति, पक्षेण सह पक्षधर्मता ज्ञानेन सह पर्वतः वह्निव्याप्य धूमविशिष्टः पर्वतः इति। तादृश वैशिष्ट्य अवगाहि ज्ञानम् अनुमितो जनकम्। वैशिष्ट्य अवगाहि ज्ञानम् इत्युक्ते पर्वतः वह्निव्याप्य धूमवान् इति ज्ञानम् अनुमितो जनकम्। तच्च पक्षे व्याप्यः इति ज्ञानं। पक्षे व्याप्यः पर्वते वह्निव्याप्य धूमः इति प्रथमं ज्ञानं। तदा द्वितीयः पक्षे व्याप्यः इत्युक्ते पर्वते वह्निव्याप्य धूमः इति प्रथमं ज्ञानं। पक्षः व्याप्यवान् इति ज्ञानं च। पर्वतः वह्निव्याप्य धूमवान् इति ज्ञानं। अनुमितिस्तु तद्विधमेव भवति। पक्षे व्याप्यः इत्युक्ते पक्षे व्याप्यः इति ज्ञानात् पक्षे साध्यं। पक्षे साध्यम् इत्युक्ते पर्वते वह्निव्याप्य धूमः इत्याकारिका भवति। पक्षः व्याप्यवान् इति ज्ञानात् किं भवति? तत्र पर्वतः वह्निव्याप्य धूमवान् इत्याकारिका भवति। यदि द्विविधादपि परामर्शात् पक्षः साध्यवान् इत्येव खलु अनुमितिः भवति। तत्र कः भेदः? पर्वते वह्निव्याप्य धूमः इति वदामः, या पर्वतः वह्निव्याप्य धूमवान् इति वदामः, तत्र द्वयोः अन्तरं किम् इत्युक्ते पक्षे व्याप्यवान् इति ज्ञाते पर्वते वह्निव्याप्य धूमः इति वदामः चेत् पक्षे तत्र सप्तम्यन्तं वर्तते इति कारणात् तत्र पर्वतः विशेषणं भवति। द्वितीयस्थाने पर्वतः वह्निव्याप्य धूमवान् इति प्रथमान्तत्वात् तत्र पर्वतः विशेष्यः भवति। प्रथमं भवति पक्षप्रकारक व्याप्यविशेष्यक परामर्शः भवति। द्वितीयं भवति पर्वतविशेष्यक व्याप्यप्रकारः क परामर्शः। अनुमितिः कथं? पक्षे व्याप्यः इति ज्ञानात् पक्षे साध्यम् इत्याकारिका। द्वितीये पक्षः व्याप्यवान् इति ज्ञानात् पक्षः साध्यवान् इति आकारिका भवति। पर्वते वह्निः, पर्वतः वह्निमान् इति द्विविधादपि परामर्शात् पक्षः साध्यवान् इत्येव खलु
लभ्यते अस्माकम् अनुमितिः। ननु वह्निं व्याप्य धूमवान् पर्वतः इति ज्ञानं विनापि यत्र पर्वतः धूमवान् इति प्रत्यक्षं भवति तदा वह्निव्याप्यः धूमः तदा वदति विविधादपि परामर्शात् पक्षः साध्यवान् इत्येव अनुमितिः इति अन्ये। ननु वह्निव्याप्य धूमवान् पर्वतः इति ज्ञानं विनापि वह्निव्याप्तिविशिष्ट पक्षधर्मता ज्ञानं नास्ति चेदपि वह्निव्याप्य धूमवान् पर्वतः इति ज्ञानं विनापि यत्र पर्वतः धूमवान् इति प्रत्यक्षं पर्वतः पर्वते यदि धूमं पश्यामः धूमः प्रत्यक्षं भवति तदा धूमं दृष्ट्वा एव वह्निव्याप्यः धूमः इति व्याप्तिस्मरणं भवति खलु। तत्र ज्ञानद्वयादेव अनुमितेः दर्शनात् तत्र एवं वदामः चेत् वह्निव्याप्य धूमः इति व्याप्तिस्मरणं भवति तदनन्तरं पर्वते वह्निव्याप्य धूमः पर्वतः वह्निमान् इति भवत्येव खलु। तदा एवं सति व्याप्तिकारणात् तदनन्तरं पक्षधर्मता ज्ञानाच्च यदि भवति चेत् अनुमितिः तदा परामर्शः इति तृतीयज्ञानस्य कः आवश्यकता द्वितीय तत्तु गौरवमेव खलु। तत्र ज्ञानद्वयादेव अनुमितेः दर्शनात् व्याप्तिविशिष्ट वैशिष्ट्यावगाहि ज्ञानं न सर्वत्र कारणं सर्वत्र परामर्शस्यैव कारणमिति वक्तुं न शक्यते। किन्तु किं वदामः व्याप्यतावच्छेदकप्रकारक व्याप्यतावच्छेदकं అంటే व्याप्यता कुत्र वर्तते व्याप्तिप्रकारक केन रूपेण व्याप्यता धूमे इति चिन्तयामः अवच्छेदकं धूमत्वं भवति खलु धूमवान् पक्षः इति धूमत्वप्रकारक पक्षता ज्ञानत्वेन द्वयोः कारणत्वं न तृतीयज्ञानस्य आवश्यकता इति मीमांसकानां वादः। तदा नैयायिकः वदति इति चेत् न यदि व्याप्यतावच्छेदक अज्ञानेपि यत्र पर्वते दूरात् अयम् आलोकः धूमः वा इत्याकारकः सन्देहः दूरात् वयं पश्यामः किञ्चित् आभामण्डलं दर्श्यते सः शुक्लवर्णः धूमः वा या आभा वा इति सन्देहः अस्माकं भवति इति चिन्तयामः संशयः वर्तते। तत्र व्याप्यतावच्छेदकं धूमत्वं भवति वा आलोकत्वं भवति वा इति संशयः वर्तते। व्याप्यता तत्र आभामण्डलं वा आलोकत्वं वा या धूमत्वं वा इति सन्दिग्धं। तदा च व्याप्यतावच्छेदकधूमत्वादिप्रकारकनिर्णय अभावेपि तादृशस्थले वह्निव्याप्यवान् इति ज्ञानम् अयम् आलोकः धूमः वा इति सन्देहः यद्यपि वर्तते पर्वतः वह्निमान् इति अनुमतिः तु भवत्येव खलु। तत् आभामण्डलमेव भवतु अन्यदा धूमः एव भवतु किन्तु पर्वतः वह्निमान् इति अनुमतिः भवति खलु। तथा च तत्र व्याप्यतावच्छेदकप्रकारकपक्षधर्मता ज्ञान अभावेपि अनुमितेः ज्ञायमानत्वात् कारणाभावे कार्यसत्त्वात्मकव्यतिरेकव्यभिचारात् तत् न सर्वत्र अनुमितिं प्रति कारणम् इति भावः तेषां मते एवम् उक्तम् आसीत्। व्याप्यतावच्छेदक अज्ञानेपि वह्निव्याप्यवान् इति ज्ञानात् अनुमिति उत्पत्तेः लाघवाच व्याप्तिप्रकारक पक्षधर्मता ज्ञानत्वेन हेतुत्वं। यदि व्याप्यतावच्छेदकम् अज्ञानं किमपि अस्माकं न ज्ञायते अभावः भवतु तत् या धूमः वा भवतु किन्तु वह्निव्याप्यवान् इति ज्ञानात् अनुमिति उत्पत्तेः लाघवमेव खलु इष्टापत्तिः खलु। व्याप्तिप्रकारक पक्षधर्मता ज्ञानत्वेन हेतुत्वं व्याप्तिः वर्तते पक्षधर्मता वर्तते ज्ञानत्वेन हेतुत्वं किञ्च धूमवान् पर्वतः इति ज्ञानात् अनुमिति आपत्तिः। तदा वदामः यदि व्याप्यः धूमः धूमवान् पर्वतः इति वदामः तदापि इति ज्ञानात् अनुमित्यापत्तिः भवति धूमवान् पर्वतः इति अनुमितेः अपि आपत्तिः भवति। व्याप्यतावच्छेदकीभूत धूमत्वप्रकारस्य पक्षधर्मताज्ञानस्य सत्त्वं व्याप्यतावच्छेदकीभूत धूमत्वं प्रकारकं पक्षधर्मताज्ञानस्य तत्र सत्त्वात् धूमवान् पर्वतः इति ज्ञानात् अपि अनुमितीय आपत्तिः भवति। न च तदानीं गृह्यमाण व्याप्यतावच्छेदकप्रकारकपक्षधर्मताज्ञानस्य हेतुत्वम् इति वाच्यं। गृह्यमाण व्याप्यतावच्छेदकप्रकारकपक्षधर्मताज्ञानत्वमेव हेतुत्वम् एवं नास्ति यद् गृह्यमाणः भवति तादृश गृह्यमाण व्याप्यतावच्छेदकप्रकारकपक्षधर्मताज्ञानमेव हेतुत्वम् इति न वाच्यम् इति वदन्ति। यदि कालान्तरे कस्यचित् धूमः वह्निव्याप्यः इति धूमत्वं व्याप्यतावच्छेदकग्रहविषयं ततः तादृशग्रहं विनापि
कालान्तरे मानसं धूमवान् पर्वतः इति पक्षधर्मता ज्ञानमात्रं जातं। तत्र धूमेपि व्याप्यतावच्छेदकधूमत्वस्य सत्त्वात् व्याप्यतावच्छेदकधूमत्वप्रकारकपक्षधर्मता ज्ञानत्वेन अवच्छेदकं धूमत्वप्रकारकं खलु तत्र पक्षधर्मता ज्ञानत्वेन केवलं धूमवान् पर्वतः इति ज्ञानस्यापि सङ्ग्रहः तदपि भवितुम् अर्हति। तत्र कारणसत्त्वेन पर्वतः वह्निमान् इति अनिमित्यापत्तिः भवति स्यात्, किन्तु नैव भवति। तदा भवेत् खलु। एवं यदि वदामः चेत् केवलं तदा ज्ञानस्यापि सङ्ग्रहः कारणसत्त्वेन पर्वतः कारणं वर्तते, कारणात् वह्निमान् इति आपत्तिः स्यात्, तत्र अनिमित्यापत्तिः स्यात्, किन्तु भवति वा तदा इत्युक्ते न भवति। तदा अनुमितिः तु तदा केवलं धूमवान् पर्वतः इति ज्ञानः यदि सङ्ग्रहं भवति तदापि कारणसत्त्वं वर्तते इति कारणात् तत्र वह्निमान् पर्वतः इति अनुमितिः तु न भवति खलु। अतः कारणसत्त्वेपि कार्याभावात्मक अन्वयव्यभिचारं तत्र भवति। अतः व्याप्यतावच्छेदकप्रकारक पक्षधर्मता ज्ञानत्वावच्छिन्नस्य न कारणत्वं, किन्तु व्याप्तिप्रकारक पक्षधर्मता ज्ञानत्वावच्छिन्नस्य एव इति नैयायिकानाम् अभिप्रायः। चैत्रस्य व्याप्तिग्रहे मैत्रस्य पक्षधर्मता ज्ञानात् अनुमितिः स्यात्। यदि तत्पुरुषीयगृह्यमाणव्याप्यतावच्छेदकप्रकारकं तत्पुरुषीयपक्षधर्मता ज्ञानं तत्पुरुषीय अनुमितो हेतुः इत्युच्यते, तदा अनन्तकार्यकारणभावः। मन्मते तु समवायसम्बन्धेन व्याप्तिप्रकारकपक्षधर्मता ज्ञानं समवायसम्बन्धेन अनुमितिं जनयति, न अनन्तकार्यकारणभावः। यदि वदामः मीमांसकवादं वयम् अङ्गीकुर्मः चेत् चैत्रस्य व्याप्तिग्रहं जातं, मैत्रस्य पक्षधर्मता ज्ञानं ज्ञातं, तदा मैत्रस्य पक्षधर्मता ज्ञानात् अनुमितिः भवेति। तदा यदि वदामः न तदा नास्ति, तत्पुरुषीयगृह्यमाणव्याप्यतावच्छेदकप्रकारकं चैत्यस्य व्याप्तिग्रहे मैत्रस्य पक्षधर्मता ज्ञानात् अनुमितिः इति वयं न वदामः। तत्पुरुषीय, पुरुषः कोऽपि भवतु, चैत्रः वा भवतु मैत्रः वा भवतु, तत्पुरुषीयगृह्यमाणव्याप्यतावच्छेदकप्रकारकं तत्पुरुषस्यैव पक्षधर्मता ज्ञानं तत्पुरुषस्य अनुमितो हेतुः इति उच्यते इति वदामः चेत् तदा अनन्तकार्यकारणभावः। चैत्राः अनेकाः भवन्ति, मैत्राः अनन्ताः भवन्ति, तत्र अनन्तानां कार्यकारणभावः एवं वक्तव्यं भवति, तत्तु अनन्तगौरवं भवति। मन्मते तु नैयायिकमते तु समवायसम्बन्धेन व्याप्तिप्रकारकपक्षधर्मता ज्ञानं समवायसम्बन्धेन अनुमितिं जनयति इति। अस्माकं मते किं भवति, समवायसम्बन्धेन व्याप्तिप्रकारकं पक्षधर्मता ज्ञानं समवायसम्बन्धेन अनुमितिं जनयति, अत्र अनन्तकार्यकारणभावः न भवति इति नैयायिकानां वादः। चैत्राख्यपुरुषस्य महानसादौ धूमः वह्निव्याप्यः इति धूमे व्याप्तिग्रहे जाते सति तदुत्तरक्षणे मैत्राख्यपुरुषस्य पर्वतः धूमवान् इति प्रत्यक्षात्मकपक्षधर्मता ज्ञानात् तस्य पक्षधर्मता ज्ञानमेव प्रत्यक्षात्मकं भवेत्। पर्वतः धूमवान् इति, धूमः इत्युक्ते तत्र वह्निः भवेदिति, तदा मैत्रस्य पर्वतः वह्निमान् इत्यनुमित्य आपत्तिः स्यात्, तदा मैत्रस्य तत्र पर्वतः वह्निमान् इति ज्ञानं स्यात्, किन्तु भवति वा, न भवति। चैत्रग्राह्यमाणव्याप्यतावच्छेदकधूमत्वप्रकारस्य पक्षधर्मता ज्ञानस्य मैत्रे सत्त्वात् यद्व्याप्तिविशिष्टं प्रकारकं व्याप्यतावच्छेदकधूमत्वप्रकारकं चैत्रग्राह्यमाणः तत्र तादृशप्रकारस्य पक्षधर्मता ज्ञानं मैत्रे वर्तते इति मैत्रे तत्र आपत्तिः स्यात् खलु, किन्तु न भवति अनुमितिः तथा। किन्तु मैत्रस्य तदा अनुमितिः भवति वा, न भवति। तदा कारणसत्त्वेपि कार्याभावात् अन्वयव्यभिचारात् गृह्यमाणव्याप्यतावच्छेदकप्रकारकपक्षधर्मता ज्ञानत्वावच्छिन्नं न कारणम् इति नैयायिकानां वादः। तत्पुरुषीयगृह्यमाणव्याप्यतावच्छेदकप्रकारक तत्पुरुषीयपक्षधर्मता ज्ञानत्वावच्छिन्नस्यैव तत्पुरुष अनुमितिं प्रति कारणत्वम् इति मीमांसकानाम् आशयः।
अन्यत्र नास्ति। यत्पुरुषेण प्रकारकं व्याप्तिग्रहं भवति स्वीक्रियते तत्पुरुषस्यैव पक्षधर्मताज्ञानं यदि चेदेव तत्पुरुषस्यैव अनुमितिः स्यात् इति मीमांसकानाम् आशयः। नैयायिकः तद्दोषयति तदा अनन्त इति। चैत्रादीनां पुरुषाणाम् अनन्त्यात् प्रतिपुरुषं तादृशकार्यकारणभाव अनन्त्यप्रयुक्तगौरवापत्तिः। अतः न मीमांसकमतं समीचीनम् इति तेषां भावः। नैयायिकः स्वमते न अनन्तकार्यकारणभावप्रयुक्तगौरवम् इति वदति सः। यदि तु व्याप्तिप्रकारकं पक्षधर्मताज्ञानं च स्वतन्त्रं कारणम् इत्युच्यते तदा कार्यकारणभावद्वयं वह्निव्याप्यः धूमः आलोकमाश्च पर्वतः इति ज्ञानादपि अनुमतिः स्यात्। इत्थं च यत्र ज्ञानद्वयं तत्रापि विशिष्टज्ञानं कल्पनीयं फलमुखगौरवस्य अदोषत्वात्। समवायेन यदि अनुमितित्वावच्छिन्नं प्रति समवायेन व्याप्तिप्रकारकज्ञानत्वावच्छिन्नं कारणम् इति एकः। यतः व्याप्तिप्रकारकम् एकः पक्षधर्मताज्ञानम् एकः द्वयमपि स्वतन्त्रेण कारणमिति स्वीकुर्मः। व्याप्तिः व्याप्तिप्रकारकम् एकः धूमः इति पक्षधर्मताज्ञानम् एकः इति स्वतन्त्रेण कारणमुच्यते तदा अस्माकं कार्यकारणभावद्वयं वर्तते। व्याप्तिप्रकारकमपि वर्तते पक्षधर्मताज्ञानमपि स्वतन्त्रेण कारणं भवति। अतः वह्निव्याप्य धूमः इति एकम् आलोकमाश्च पर्वतः इत्यपि ज्ञानात् अपि अनुमितिः स्यात्। एकः भवति व्याप्तिप्रकारकम् इत्युक्ते वह्निव्याप्य धूमः पक्षधर्मताज्ञानम् आलोकमाश्च पर्वतः इति ज्ञानादपि अनुमितिः स्यात् खलु। इत्थं च यत्र ज्ञानद्वयं तत्रापि विशिष्टज्ञानमेव कल्पनीयं फलमुखगौरवस्य अदोषत्वात् इति। तदा इति समवायेन अनुमितित्वावच्छिन्नं प्रति समवायेन व्याप्तिप्रकारकज्ञानत्वावच्छिन्नं कारणम् इति एकः भवति। समवायेन अनुमितित्वावच्छिन्नं प्रति समवायेन पक्षधर्मताज्ञानत्वावच्छिन्नं च कारणम् इति अपरः कार्यकारणभावः कारणद्वयं तत्र वर्तते। एतत् कार्यकारणभावद्वयकल्पनं गौरवं तदपेक्षया अस्मन्मते समवायेन व्याप्तिप्रकारकपक्षधर्मताज्ञानत्वावच्छिन्नं समवायेन अनुमितित्वावच्छिन्नं प्रति कारणम् इत्येकस्यैव कार्यकारणभावं परं लाघवम् इति नैयायिकानाम् अभिप्रायः। एवं कारणद्वयं स्वीकृत्यापि गौरवं भवति। तदपेक्षया अस्माकं मते व्याप्तिप्रकारकपक्षधर्मताज्ञानत्वावच्छिन्नम् अनुमितित्वावच्छिन्नं प्रति कारणम् इति वदामः चेत् न तद् गौरवमिति। फलम् इत्युक्ते कार्यकारणभावग्रहः तन्मुखं तदधीनं गौरवं कार्यकारणभावग्रहोत्तरम् उत्पन्नस्य गौरवज्ञानस्य कारणतः निश्चयप्रतिबन्धकत्व असम्भवात्। तत्र गौरवं यावत् नास्ति यदा मीमांसकानां वादे वर्तते अत्र अस्माकं मते किञ्चित् लाघवमेव वर्तते। अतः वयं किं वदामः व्याप्तिप्रकारकपक्षधर्मताज्ञानत्वावच्छिन्नं समवायेन यद्भवति समवायेन अनुमितित्वावच्छिन्नं प्रति कारणम्। अनुमितिः कार्या इति चेत् तत्र कारणं तु व्याप्तिप्रकारकपक्षधर्मताज्ञानत्वावच्छिन्नमेव कारणम् इति नैयायिकानां वादः। धन्यवादाः।